अप्रतिरथानुवाकः शिवाय नमः आशिष्यशानो वृषभो न युध्मो घना घनः क्षोभनश्चर्षणीनाम् सङ्क्रन्दनो निमिषयेकवीरः शतकम् सेना अजयत् सागमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना युत्कारेण दुश्च वनेन धिष्णुना तदिन्द्रेण जयत तत्सहध्वंयुतो नरयुषुहस्तेन वृष्णा शैषुहस्तैः सनिषङ्गभिर्वशीषग्रश्रेष्ठा सैध इन्द्रो गणेन सगुंसृष्टजित् सोमपावाकुशध्योद्युधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहा मित्रागुम् अपबाधमानः प्रभञ्जन् सेनाः प्रमृणो युधा जयन्नस्मागमेऽध्यलिता रथानाम् गोत्रभिदम् गोविदम् वज्रबाहुम् जयन्तमज्मप्रमृणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो नु सगुम्रबध्वम् बलविज्ञायस्थविरः प्रवीरः सहस्वानुवाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित् अभिगोत्राणि सहसागाहमानो दायो वीरः शतमन्युरिन्द्रः दुश्चवनप्रतनाषाढयुध्योऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्रहासान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेना नाम विभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञःदित्यानाम् मरुतागुम् शर्ध उग्रम् महामनसाम् भुवनच्यवानाम् घोषो देवानाम् जयतामुदस्थात् अस्माकमिन्दः समृतेषध्वजेष्वस्माकम् यायिषवस्ता जयन्तु अस्माकम् वीरा उत्तरे भवन्त्वस्मानुदेवावताहवेषु उद्धरिडयमघवन्नायुधान्युत्सत्त्वनाम् मामकानाम् महागुंसि उद्धृत्रहन्वाजिनाम् वाजिनान्युद्रथानाम् जयतामेतु घोषः उपप्रेतजयतारस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सथ अवसृष्टा परापदसरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषाम् कञ्चनोर्चिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ता उरोर्वरीयो वरिवस्ते अस्तु जयन्तम् त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमाराविशिख इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु कवचाय हुम्